प्रथमोऽध्यायः श्रीगणेशाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुपन्त्या सह बृहत्युष्णीहा ककुप्सुचिभिः शम्यन्तु त्वा द्विपदाज्यास्त्रिपदाज्यास्सखट्पदाः विच्छन्दाज्याश्च षच्छन्दाः शुचिभिः शम्यन्तु त्वा सहस्तोमाः सहस्छन्दस आवृतः शः प्रमारिखयः सप्तदैव्याः पूर्वे खां पन्थामनुदृश्य धीरा अन्वाले वीरेरत्यो नरस्मिन् जजाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन् तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीखिलो जजिने कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत् प्रज्ञानमुतचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखी यस्मिन् प्रतिष्ठिता रथनाभा विवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्यान्नेनीयते विशुभ्रिवाजिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। द्वितीयोऽध्यायः हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात शभूमिद्गुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्नेनातिरोहति
एतावानस्य महिमा तो ज्यायाश्च पुरुखः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध उदयत्पुरुखः पादोस्येहाभवत् पुनः ततो विख्वं व्यक्रामत्सासनानशने अभि ततो विराड जायत विराजो अधिपुरुखः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञा सर्वभूतः संभृतं बृहदाज्यं पशुंस्ताश्चक्रे वायव्यानारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतरिचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावोह जज्ञिरे तस्माज्जाता अजावयः तं जज्ञं बर्हिः प्रोक्ष्यन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च ये यत्पुरुखं व्यदधुः ततिधाव्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैष्यः पदव्यागुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं श्रीष्णोर्द्यो समवर्तत पदव्यां भूमिर्दृशः श्रोता तथा लोकान् अकल्पयन् यत्पुरुखेण विखादेवा जज्ञमतन्वत पसन्तोष्यासीदाज्यं गृह्म इदमः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तशमिधः कृताः देवाज्यज्ञन्तन्वाना अवदनन् पुरुखं पशुं जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मृत्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वातिमितुमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तु देवा अग्रे तदब्रुवन्
यस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मी च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तम् इष्णन्निखाणामुम इखाण सर्वलोकं इखाण हरि ओम। तृतीयोऽध्यायः। हरि ओम। आसुः शिशानो वृषभो न भीमो घनाघनः क्षोभणश्च रेखणीनां संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयत् साकमिन्द्रः संक्रन्दनेनानिमिखेण जिष्णुना द्युत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वं ज्युधो नर इकुहस्तेन वृष्णा इकुहस्तैः सनिखङ्गिभिर्वशी सगुंसृष्टा सयुध इन्द्रो गणेन सगुंसृष्टजित्सोमपाबाहुसर्जुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामितिरान् अपबाधमानः प्रभञ्जन्सेनाः प्रमिण्यो ज्युदाजयन्नस्माकमेध्यपितारथानां वरविज्ञायस्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिशतवासहो जाजैत्रमिन्द्ररथमाकिष्टगोवित गोत्रविदं गोविदं व्रजबाहुं जयन्तमज्म प्रमीण्यन्तमोजसा हिमगुं सजाता अनुवीर यध्वमिन्द्रगुं सखायो अनुसगुं रवध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रेतनाखाडजुद्योस्माकगुंसेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्द उग्रम् महामनसां भुवनच्यवानां गोखो देवानां जयतामुदस्थात उद्धरेखयमघवन्नायुधान्युसत्त्वनां मामकानां मनागुंसि उद्वृत्रहन् वाजिनान्युद्रथानां जयतां जन्तु गोखाः अस्माकमिन्द्रः संवृते खुध्वजे कुस्माकं ज्या इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन् कुस्मा उदेवा अवताहवेखु
अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यक्वे परे हि अभिप्रेहि निर्दः हृत्सु शोकैरन्ध्रेणामित्रास्तमसा सचन्ताम् अवसृष्टा परापतसरभ्ये ब्रह्म सगुंसिते गच्छामित्रान् प्रपद्य स्वमामिखां कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु बाहवो नाधिक्या यथा सथ असौज्यासेना मरुतः परेखामवैति न ओजसा स्प्रधमाना ताङ्गुहत तमसा पव्रतेन यथा मे अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिषिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मज्यच्छतु विश्वाः शर्मज्यच्छतु मर्माणिते परमणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोत्परीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। चतुर्थोऽध्यायः। हरिः ॐ बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधति न्यपता बविरुतं वातजूतो जो अभिरक्षति मना प्रजाः उपोखपुरुधा विराजति उदुतियं जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भूरण्यन्तं जना अनुत्वं वरुण पश्यसि दैव्यावद्वर्ज्यू आगतगुं रथेन सूर्यत्वचा मध्वाजन्यगुं समञ्जाथे तं प्रत्नथायं वेनश्चितिरं देवानां तं प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठथातिं वरेः खदगुं स्वरविदं प्रतीचीनं वृजनन्दोहसे धुनिमासुञ्जयन्तमनुयासु वर्धसे अयं वेनश्चोदयत् कृष्णिगर्भात् ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चितिरं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्थस्थुखश्च आन ईडाभिविदथे सुषष्टि विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीखा जदद्य कच्च वृत्रहन्नुदगा अविसूर्य
सर्वं तदिन्द्र ते वसे तरणी विश्वदरेखतो ज्योतिष्कृदसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मधिया कर्तुर्विततगुं सञ्जभार यदेदयुक्तः हरितः सदस्थादात्रिवासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरूपस्थे अनन्तमन्यदृषदस्य पाजः कृष्णमन्यधरितः संवरन्ति वर्णमः असि सूर्यवडादित्यमः असि महस्ते सतो महिमापनस्य ते धादेवमः असि वडसूर्यस्रवसामः असि सतरादेवमः असि मह्नादेवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्ष्यत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम अधिया देवा उदिता सूर्यस्य निरगुंहसः पिप्रीता निरपद्यात तन्नो मितिरो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा व्रतमानो निवेशयन्नमृतं व्रत्यञ्च हिरण्येन सविता रथेना देवो ज्याति भुवनानि पश्यन् हरि ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुव्यामुतते नमः जाते रुद्रशिवा तनुरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिशन्ता विचाकशी ज्यामिखुं गिरिशन्तहस्ते विभर्ख्यस्तवे शिवाङ्गिरिततिराङ्कुरुमाहि गुंसीः उरुखं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्यवोचदधिवक्ता प्रथमो दैव्यो भिखक अहिंस सर्वाञ्जं भयं सर्वाश्च जातु धान्यो दराचिः पराशुभ असौजस्ताम्रो अरुण उत बभ्रुषुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखागुंहेड इमहे असौज्यो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे
अथोज्यस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वनस्त्वमुभयोरात्न्योर्ज्यां ज्यासते हस्तैखवः पराता भगवोऽप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य ज्या इखव आभूरस्य निखङ्गधीः ज्याते हेतिरिमि दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणत्तु विश्वतः अथोज्य इकुदिस्तवारे अस्मन्निधेहि तम् अवततीय धनुष्ट्वगुं सहस्राक्षसते खुधे निसीर्ज्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तवधन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधी पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररीरिखः मानस्तोकेतनये मान आयुखि मानो गोकुमानो स्वेखुरीरिखः मानो वीरान्नुद्रभामिनो बधिरहविक्मन्तः शतमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशांशपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सक्पिञ्जराय त्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताइने क्षेत्राणां पतये नमो नमः भूताय हन्त्रे वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चै घोखाया क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्थीनानां पतये नमो नमो निचेरवे परिसरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिगांसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिले गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यः नमो नम आतन्वानेभ्यः
प्रतिददानेभ्यश्च वो नमो नमः आयस्यद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपदिभ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः शभाभ्यः शभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आभ्याधिनीभ्यो विविधयन्तिभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गृह्येभ्यो गृह्यपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्वकेभ्यश्च वो नमः नमस्तक्षेभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः त्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेधुष्टमाय चेखुमते च नमो रस्वाय च वामनाय च नमो बृहते च वरेखीयसे च नमो वृद्धाय च शवृद्धे च नमो ग्र्याय च प्रथमाय च नम आशवे च जीराय च नमः शीघ्र्याय च शिव्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्विप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुधिन्याय च नमः शोभ्याय च प्रतिसर्ज्याय च नमो ज्याम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नम ऊर्वर्ज्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुखेणाय च सुरथाय च नमः शूराय च भवेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभियाय च हनन्याय च नमो विष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तिक्षिणे खवे चायुधिने च नमः स्वायुधाय सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च शर्ष्याय च नमो नादेयाय च वैशन्त्याय च नमः कूप्याय च वट्याय च नमो विधिर्याय च तप्याय च नमो मेघ्याय च विद्युतीयाय च नमो वर्ख्याय च नमो क्वात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रीवधाय च दूरेवधाय च नमो
अन्त्रेय च नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च पार्ज्याय च वार्ज्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः सख्याय च फेन्याय च नमः सिकत्याय च प्रभाज्याय च नमः किगुंशिलाय च क्षेणाय च नमः कपर्दिने च पुलस्तये च नमः ईर्ण्याय च प्रपथ्याय च नमो वर्ज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो हृदज्याय च निविक्याय च नमः काट्याय च गौवरेष्ट्याय च नमः शुष्क्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्वर्ज्याय च शूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः इहुकृद्भ्यो धनुष्कृभ्यश्वो नमो नमो वः किरीकेभ्यो देवानागुंहृदयेभ्यो नमो विचिन्वतकेभ्यो नमो विचिन्वतकेभ्यो नमः आनिरेहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानां मेघां पशूनां माभेर्मारोन्मोचनः किञ्चनाममत इमा रुद्राय तव से कपर्दिने क्षयत्वीराय प्रभरामये मतिः यथा समसद्विपदे चतुर्पदे विश्वं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाः भेखजी शिवा ऋतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हे त्रिविणक्तु परित्वे खस्य दुर्मतिरगायोः अवस्थिरा मगवद्भ्यस्तनुख्वमी दुष्टो कायतनयाय मृड मी दुष्टशिवतमशिवो न सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रदागै विकीर्द्रविलोहित नमस्ते अस्तु भगवः ज्यास्ते सहस्रगुंहेतयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जे रुद्रा अधिभूम्याम् ते खागुं सहस्रयोजने वदन्मानि तन्मसि अस्मिन् महत्यर्णवन्तरिक्षे भवा अधि ते खागुं सहस्रयोजने वदन्मानि तन्मसि नीलग्रीवाः शितिकण्ठादिवपुं रुद्रा उपसिताः ते खागुं सहस्रयोजने वदन्मानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अदक्षमाचराः ते खागुं सहस्रयोजने वदन्मानि तन्मसि जे वृक्षे कुशकपिञ्जरा नीलग्रीवा विलोहिता ते खागुं सहस्रयोजने वदन्मानि तन्मसि जे भूतानामधिपतयो विशिखास कपर्दिनः ते खागुं सहस्रयोजने वदन्मानि तन्मसि जे पथां पदिरक्ष ऐलवृता आयुर्जुदः ते खागुं सहस्रयोजने वदन्मानि तन्मसि
जे तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः ते खागुंसहस्रयोजने वधन्वानि तन्मसि जेन्ने कुविविध्यन्ति पात्रे कुपिबतो जनान्न ते खागुंसहस्रयोजने वधन्वानि तन्मसि जयतावन्तस्य भूयागुंसदिशो रुद्रावितस्थिरे ते खागुंसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे खाम्बरेख इकवा तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विग्मो जसनो द्वेष्टितमेखाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जन्तरिक्षे जे खाम्बात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर् दशोर्ध्वा तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विग्मो जसनो द्वेष्टितमेखाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नमिघवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वा तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विग्मो जसनो द्वेष्टितमेखाञ्जम्बे दद्मः ॐ स्वः ॐ भुवः ॐ भुः हरिः ॐ अष्टोऽध्यायः हरि ॐ वयगुं सोमव्रते तव मनस्तनूखुबिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्व स्वाहैखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदिमज्जवदेवन्त्र्यम्बकं यथा नो वस्य संस्करद्यथा नः श्रेयसंस्करद्यथा नो व्यवसाययात भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव वन्दनादितो मुक्षीयमामुतः एतते रुद्रा वसन्तेन परो मुजवतोतिः अवदतधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोति त्र्यायुखं जमदग्नेः कश्यपस्य त्र्यायुखं जिद्देवे खुत्र्यायुखं तन्नो अस्तु त्र्यायुखं शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ सप्तमोऽध्यायः हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च सासवाश्च वियुग्वाचक्विक्षिपः स्वाहा अग्निगुं हृदयेनाशनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं जक्ना सर्वं तस्नाव्यामीशानं मन्युना महादेवमन्तः
परे शब्देनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंगिनिकोश्याभ्याम् उग्रल्लोहितेन मित्रगुं सौव्रतेन रुद्रं दौर्व्रतेनेन्द्रं पक्रीडेन मरुतो बलेन साद्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य च कृच्छर्वस्य वनिष्ठुः पशुपतेः पुरी तत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहास्थभ्यः स्वाहास्थभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संज्ञासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचि स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसि स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्यै स्वाहा प्रायश्चित्तै स्वाहा लेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यां स्वाहा हरि ओम। अष्टमोऽध्यायः हरि ओम। वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे भीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वरश्च मे जजनेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जजनेन कल्पन्ताम् ओजश्च मे सहस्रम आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानिश्च मे त्रीणि च मे परोगुंखि च मे शरीराणिश्च म आयुश्च मे जरा च मे जजनेन कल्पन्ताम् ज्येष्ठञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे बरिमा च मे रथिमा च मे बरेखिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जजनेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिक्ष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जजनेन कल्पन्ताम्
ऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयश्च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे जनेन कल्पन्ताम् सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वशीयश्च मे यशश्च मे जनेन कल्पन्ताम् ऊर्च मे सुनिता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सद्दिश्च मे शपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे जनेन कल्पन्ताम् रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे पूयवं च मे शीतं च मे नं च मे चुच्च मे जनेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च म इद्धं च म रिद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे जनेन कल्पन्ताम् बृहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जनेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जनेन कल्पन्ताम् अग्निश्च म आपश्च मे विरुधश्च म ओषधयश्च मे कृष्टपश्चाश्च मे कृष्टपश्चाश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे धश्च म एमश्च म इत्या च मे गतिश्च मे जनेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे ऊखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जनेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जनेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणिश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जनेन कल्पन्ताम् अगुंसुश्च मे रश्मिश्च मे धाव्यश्च मे धीपतिश्च म उपागुंसुश्च मेऽन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थि च मे जनेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे
मरुत्वतीया समे निष्केवल्यसमे सावित्रश्चमे सारस्वतश्चमे पाक्नीवतसमे हार्योजनसमे जिग्नेन कल्पन्ताम् रुचसमे चमसाश्चमे वायव्यानिशमे द्रोणकलशश्चमे ग्रावाणश्चमे धिखवणे चमे पूतभृच्चम आधवनीयश्चमे वेदिश्चमे बर्हिश्चमे बवृथश्चमे स्वगाकारश्चमे जिनेन कल्पन्ताम् अग्निश्चमे धर्मश्चमे कश्चमे सूर्यश्चमे प्राणश्चमे स्वमेधश्चमे पृथिवी चमे दितिश्चमे द्यौश्चमेऽङ्गुलयः सक्वरयो दिशश्चमे जिग्नेन कल्पन्ताम् व्रतञ्चमरितवश्चमे तपस्समे संवत्सरश्चमे होरात्रे ऊर्वष्टिवे बृहदथन्तरे चमे जिग्नेन कल्पन्ताम् एकाचमे त्रिशश्चमे पञ्चचमे सप्तचमे नवचम एकादशचमे त्रयोदशचमे पञ्चदशचमे सप्तदशचमे नवदशचम एकविंशतिश्चमे त्रयोविंशतिश्चमे पञ्चविंशतिश्चमे सप्तविंशतिश्चमे नवविंशतिश्चमे एकत्रिंशच्चमे त्रयस्त्रिंशच्चमे जिनेन कल्पन्ताम् चतुर्दशमे तौस्समे द्वादशचमे षोडशचमे विंशतिश्चमे चतुर्विंशतिश्चमे ष्टाविंशतिश्चमे द्वात्रिंशच्चमे षट्त्रिंशच्चमे चत्वारिंशच्चमे चतुश्चत्वारिंशच्चमे ष्टाचत्वारिंशच्चमे जिनेन कल्पन्ताम् त्र्यविंशमे द्वितीयवार्षमे पञ्चाविंशमे त्रिवसाचमे तुर्जवार्षमे जिनेन कल्पन्ताम् पष्टवार्षमे उक्षाचमे वसाचम ऋखभस्समे वेहस्समे नर्वाश्चमे धेनुस्समे जिनेन कल्पन्ताम् आजाय स्वाहा प्रसवाय स्वाहा पीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा अर्पतये स्वाहा हन्ये मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहान्त्याय भौमनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणित्राय जन्ता सिजमनवूर्जे त्वा वृष्टयित्वा प्रजानां त्वाधिपतियाय आयुर्जिनेन कल्पन्तां प्राणो जिनेन कल्पन्तां चक्षुर्जिनेन कल्पन्तां श्रोत्रं जिनेन कल्पन्तां वाक्जिनेन कल्पन्तां मनो जिनेन कल्पन्तामात्मा जिनेन कल्पन्तां ब्रह्मा जिनेन कल्पन्तां ज्योतिर्जिनेन कल्पन्तां सूर्यजिनेन कल्पन्तां पृष्ठं जिनेन कल्पन्तां यज्ञेन कल्पन्ताम् स्तोमस्य यजुस्सरिक्षसामस्य व्ययश्च रथन्तरं च स्वरदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेत् स्वाहा हरिः ॐ शान्त्यध्यायः हरिः ॐ ऋचं वाचं प्रपदे मनोजजु प्रपदे शामप्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहौजो मयि प्राणापानौ
जन्मे छिद्रं चक्षुको हृदयस्य मनसो भाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः कया नक्षत्र आभुवदूति सदा वृदः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानां मग्गुं हिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिखुणः सखीनामविता जरित्रीणां शतं भवास्यूतिभिः कया त्वन्न ऊतिया विप्रमन्दसे बृहन्न कया स्तोत्रिभ्य आवद इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे सञ्चतुष्पदे शन्नो मित्रः शं वरुणः सन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतां सन्नस्तपतु सूर्यः सन्नः कनिक्रददेवः प्रजन्यो अविबरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिदीयतां सन्न इन्द्राग्नि भवतामौभिः सन्न इन्द्रा वरुणारातहव्या शन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमा शुभिताय संज्यो शन्नो देवीरविष्ठय आपो भवन्तु पीतये संज्योरविस्रवन्तु नः श्योना पृथिवीनो भवानिक्षरा निवेशनि यच्छानः शर्मशप्रथाः आपो इष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोर्जस्य क्षयाय जिन्वथ आपो जनयथा च न द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रिगुंहमाज्योक्ते सन्दृशि जीव्या संयोक्ते सन्दृशि जीव्या नमस्ते हरसे शोचिके नमस्ते अस्त्वर्चिके अन्यास्ते अस्मत्पन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो जतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः सुमित्रिया न आप ओखदयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोष्मान् द्वेष्टिजं च वयं द्विग्मः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरद पश्येम शरदः शतं जीवेम शरदः शतगुं
शृणुयाम शरदः शतं पब्रवाम शरदः शतं मदीनाश्याम शरदः शतं भूयश्च शरदः शतात् हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखलीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मज्यम् ॐ विष्णोरराटमसि विष्णोः स्नप्स्त्रेस्थो विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि वैष्णवे त्वा ॐ अग्निर्देवता पातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपदयामि सद्यो जाता वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवोऽस्मि सदाशिवोऽहम् ॐ शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु माहि गुंसीः निवर्तजाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुभ जद्भद्रं तन्न आशुभ ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ॐ सर्वे खाम्बायखवेदानागुङ्गसूजसाम सर्वे खामेवैनमे तद्वेदाना गुङ्ग्रसेनाभिकिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु यदक्षरपदभ्रष्टं मात्राहीनं च भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वरः अनेन कृतेन रुद्राभिषेककर्मणा श्रीभवानी शङ्करमारुद्रप्रियतां नमः सदाशिवार्पणमस्तु।